నారాయణీయం దశకం 79 బలసమేత బలానుగతో భవాన్ పురమగాహత భీష్మకమానితః ద్విజసుతం త్వదుపాగమవాదినం ధృతరసా తరసా ప్రణనామసా భువనకాంతమవేక్ష భవద్వపుః నృపసుతస్య निशम्य च चेष्टितं विपुलखेदजुषां पुरवासिनां सरुदितैरुदितैरगमन्निशा तदनुवन्दितुमिन्दुमुखी शिवां विहितमङ्गलभूषणभासुरा निरगमद्भवदर्पितजीविता स्वपुरतः पुरतः सुभटावृता कुलवधूभिरुपेत्य कुमारिका गिरिसुतां परिपूज्य च सादरं मुहुरया च तत्पदपङ्कजे निपतिता पतितां तव केवलम् समवलोक्य कुतूहलसङ्कुले नृपकुले निभृतं त्वयि च स्थिते नृपसुता निरगाद्गिरिजालयात् सुरुचिरं रुचिरञ्जितदिग्मुखा भुवनमोहनरूपरुचा तदा विवसिता किल राजकदम्बया त्वमपि देवकटाक्षविमोक्षणैः प्रमदया मदयाञ्च कृशे मनाक् क्वनु गमिष्यसि चन्द्रमुखीति तां सरसमेत्य करेण हरन्क्षणात् समधिरोप्य रथं त्वमपाहृता भुवि ततो विततो निनदो द्विषाम् क्वनु गतः पशुपालयिति क्रुधा कृतरणाय दुभिच्छजिता नृपाः न तु भवानुदचाल्य ततैरहो विसुनकैः केसरी तदनु रुक्मिणमागतमाहवे वदमुपेक्ष निबध्य विरूपयन् हृतमदं परिमुच्य बलोक्तिभिः पुरमया रमया सह कान्तया नवसमागमलज्जितमानसां प्रणयकौतुकजुम्बितमन्मथाम् अरमयः खलु नाथ यथा सुखं रहसितां हसितां सुलसन्मुखीम् विविधनर्मभिरेव महर्निशं प्रमदमाकलयन् पुनरेकदा ऋजुमतेः किल वक्रगिरा भवान् वरतनोरतनोदतिलोलताम् तदधिकैरथलालनकैसलैः कौसलैः प्रणयिनीमधिकं सुखयन्निमाम् अयि मुकुन्द भवच्चरितानि नः प्रगदतां गदतान्तिमपाकुरु नारायण अखिल गुरो भगवन्नमस्ते सर्वं श्रीकृष्णार्पणमस्तु।